हरि ओं श्रीमन्नारायणीयं दशकमिरुपति ए क्षीराब्धिमथनवं कूर्मावतारवं दिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रदिमृदिदेशशापशक्रं काक्षान्तिस्तुतितरदेवतांशजानाम् शापेन प्रथिदजरेधनिर्जरेन्द्रे देवेश्यप्यसुरजितेषु निष्प्रभेषु शर्वाद्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्दमाभुः ब्रह्माद्यै स्तुतमहिमा चिरं तदानीं प्रादुष्यन्वरदपुरपरेण धाम्ना हे देवादिति चकुलैर्विधाय सन्धिं पीयूषं परिमथतेधि पर्यशास्त्वं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द सन्धानं कृतवदि दानवैसुरौघे मन्थानं नयदि मदेन मन्दराद्रिम् भ्रष्टेस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयपयोधौ आधाय द्रुतमथवासु किं वरत्रां पाधोधौ विनिहितसर्वबीजले प्रारब्धे मथनविधौ भुजगमुखे करोसुरारीन् क्षुब्दाद्रौ क्षुभिदजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषी कमठतनुं कठोरपृष्ठां सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द वज्रादिस्थिरतरकर्परेण विष्णो विस्तारात्परिगतलक्ष्ययोजनेन अम्भोधे कुहरगदेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथमुनिनेध उन्मग्ने झडिदि तदाधराधरेन्द्रे निर्मेधुर्दृढमिह सम्मदेन सर्वे आविश्यद्युतयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्धामभ्रमणजवोन्नमद्गिरीन्द्रन्यैस्त्यैकस्थिरतरहस्तपङ्गजं त्वाम् अब्रान्दे विधिगिरिशादयप्रमोदाद् उद्भ्रान्दादुनुबुरुपात्तपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्जिदार्ते कारुण्यात् तव किल देववारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाणे तत्राब्धौ चिरमधिदेविनिर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन्पवनपुरेश पाहिरोगाद् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द हरि ओम्